नमः संस्कृताय मित्राणि। आज हम टीजीटी के सिलेबस में जो पुल्लिंग के शब्द रूप हैं सभी के पारायण करेंगे। क्या वैद्य जी? जी। अकारांत पुल्लिंग बालक अर्थात बालक। हम लोग कीर्तन की तरह इसका वाचन करेंगे, जैसे राम और श्री कृष्ण का किया जाता है। ठीक उसी प्रकार सबसे पहले एक वचन, फिर द्विवचन, फिर बहुवचन, क्रमशः इसी तरह आगे भी करते रहेंगे निरंतर। बालकः बालकं बालकेन बालकाय, बालकः बालकं बालकेन बालकाय, बालकात् बालकस्य बालकेः बालक, बालकात् बालकस्य बालकेः बालक, बालकौ बालकौ बालकाभ्यां बालकाभ्यां, बालकौ बालकौ बालकाभ्यां बालकाभ्यां, बालकाभ्यां बालकयोः बालकयोः हे बालकौ, बालकाभ्यां बालकयोः बालकयोः हे बालकौ, बालकाः बालकान् बालकैः बालकेभ्यः, बालकाः बालकान् बालकैः बालकेभ्यः, बालकेभ्यः बालकानां बालकेषु हे बालकाः, बालकेभ्यः बालकानां बालकेषु हे बालकाः। अब तादृश मतलब उसकी तरह। तादृशः तादृशं तादृशेन तादृशाय, तादृशः तादृशं तादृशेन तादृशाय, तादृशा तादृशस्य तादृशेः तादृश, तादृशा तादृशस्य तादृशेः तादृश, तादृशौ तादृशौ तादृशाभ्यां तादृशाभ्यां, तादृशौ तादृशौ तादृशाभ्यां तादृशाभ्यां, तादृशाभ्यां तादृशयो तादृशयो हे तादृशौ, तादृशाभ्यां तादृशयोः तादृशयोः हे तादृशौ, तादृशाः तादृशां तादृशै तादृशेभ्यः, तादृशाः तादृशान् तादृशैः तादृशेभ्यः, तादृशेभ्यः तादृशानां तादृशेषु हे तादृशाः, तादृशेभ्यः तादृशानां तादृशेषु हे तादृशाः। अब अकारांत पुल्लिंग शब्द विश्वपाह अर्थात संसार का रक्षक। विश्वपाह विश्वपां विश्वपा विश्वपे, विश्वपाः विश्वपां विश्वपा विश्वपे, विश्वपः विश्वपः विश्वपी हे विश्वपाह, विश्वपः विश्वपः विश्वपी हे विश्वपाः, विश्वपौ विश्वपौ विश्वपाभ्यां विश्वपाभ्यां, विश्वपौ विश्वपौ विश्वपाभ्यां विश्वपाभ्यां, विश्वपाभ्यां विश्वपो विश्वपो हे विश्वपौ, विश्वपाभ्यां विश्वपौ विश्वपो हे विश्वपौ, विश्वपाः विश्वपः विश्वपाभि विश्वपाभ्यः, विश्वपाः विश्वपः विश्वपाभि विश्वपाभ्यः, विश्वपाभ्यः विश्वपां विश्वपासु हे विश्वपाः, विश्वपाभ्यः विश्वपां विश्वपासु हे विश्वपाः। हा मतलब गंधर्व। हा हाम हा है, हा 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 हाम हा है, हा हा हे हा हा हे हा हौ हाभ्यां हाभ्यां, हाभ्यां हाभ्यां, हाभ्यां हाहौ हे हाभ्यां हाहौ हे हाहौ। हाँ वैद्य जी, हमने हाहा बोल दिया था, आप हे हाहौ बोले। हाहाभ्याम हाहौ हे हाहौ, हा हाहान हाहाभि हाहाभ्य, हाहान हाहाभि हाहाभ्यः, हाहाभ्य हाहाम हाहासु हे हाहा, हाहाभ्यः हाहाम हाहासु हे हाहा। इकारांत पुल्लिंग शब्द कवि। कविः कविं कविना कवये,
कविः कविं कविना कवये कवे कवे कवौ हे कवे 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 कवौ हे कवे कवि कवि कविभ्यां कविभ्यां कवि कवि कविभ्यां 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 कव्यो कव्यो हे कवि कविभ्यां कव्यो हे कवि कवयः कवीन् कविभिः कविभ्यः कवयः कवीन् कविभिः कविभ्यः कविभ्यः कवीनां कविषु हे कवयः कविभ्यः कवीनां कविषु हे कवयः। इसी तरह पति का भी है आगे। स्वामी अर्थात मालिक। पतिः पतिं पत्याः पति पतिः पतिं पत्याः पते पत्युः पत्युः पत्यौ हे पते पत्युः पत्युः पत्यौ हे पते पति पति पतिभ्यां पतिभ्यां पति पति पतिभ्यां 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 पत्युः पत्यौ हे पति पतिभ्यां पत्यो पत्यो हे पति पतयः पतीन् पतिभिः पतिभ्यः पतयः पतीन् पतिभिः पतिभ्यः पतिभ्यः पतीनां पतिषु हे पतयः पतिभ्यः पतीनां पतिषु हे पतयः। भूपति मतलब राजा। भूपतिः भूपतिं भूपतिना भूपतये भूपति भूपतिं भूपतिना भूपतये भूपते भूपते भूपतौ हे भूपते भूपतेः भूपतेः भूपतौ हे भूपते भूपति भूपति भूपतिभ्यां भूपतिभ्यां भूपति भूपति भूपतिभ्यां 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 भूपत्यो भूपत्यो हे भूपति भूपतिभ्यां भूपत्यो भूपत्यो हे भूपति भूपतय भूपतीन् भूपतिभिः भूपतिभ्यः भूपतया भूपतीन् भूपतिभिः भूपतिभ्यः भूपतिभ्यः भूपतीनां भूपतिषु हे भूपतयः भूपतिभ्यः भूपतीनां भूपतिषु हे भूपतयः। सखी अर्थात मित्र, ये भी पुल्लिंग का ही है। इकारांत पुल्लिंग का है। ऐसे दीर्घ इकारांत पुल्लिंग का है, वो भी पुल्लिंग ही है। आगे मिलेगा वो भी। सखा सखायं सख्या सखे सखा सखायं सख्या सखे सख्युः सख्युः सख्यौ हे सखे सख्युः सख्युः सख्यौ हे सखे सखायौ सखायौ सखीभ्यां सखीभ्यां सखायौ सखायौ सखीभ्यां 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 सख्यो सख्यो हे सखायौ सखीभ्यां सख्यो सख्यो हे सखायो सखायः सखीन् सखिभिः सखीभ्यः सखायः सखीन् सखीभिः सखीभ्यः सखीभ्यः सखीनां सखिषु हे सखायः सखीभ्यः सखीनां सखीषु हे सखायः। दीर्घ इकारांत पुल्लिंग है। प्रधि मतलब अच्छा ध्यान करने वाला। वैद्य जी आप भी अच्छा ध्यान करेंगे तो आपको शब्द रूप याद हो जाएगा। प्रधि प्रध्यम प्रध्या प्रध्ये प्रधि प्रध्यम प्रध्या प्रध्ये प्रध्या प्रध्यः प्रधिः प्रधिः प्रध्यः प्रध्यः प्रधिः प्रध्यः हे प्रधि है। हे प्रधि। हाँ बच्चे। प्रध्यौ प्रध्यौ प्रधिभ्यां प्रधिभ्यां प्रध्यौ प्रध्यौ प्रधिभ्यां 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 प्रध्यो प्रध्यो हे प्रध्यौ प्रधिभ्यां प्रध्यो प्रध्यो हे प्रध्यौ प्रध्यः प्रध्यः प्रधिभिः प्रधिभ्यः प्रध्यः प्रध्यः प्रधिभिः प्रधिभ्यः प्रधिभ्यः प्रध्यां प्रधिषु हे प्रध्यः प्रधिभ्यः प्रध्यां प्रधिषु हे प्रध्यः। सुधी मतलब पंडित अर्थात विद्वान।
सुधी सुधियम सुधिया सुधिये। सुधी सुधियम सुधिया सुधिये। सुधियः सुधियः सुधीः सुधिः। सुधियः सुधियः सुधीः सुधिः। सुधियौ सुधियौ सुधीभ्यां सुधीभ्यां। सुधियौ सुधियौ सुधिभ्यां सुधिभ्यां। ध में बड़ी की मात्रा है। सुधीभ्यां सुधियो सुधियो हे सुधियो। सुधिभ्यां सुधियो सुधियो हे सुधियौ। सुधियः सुधियः सुधिभिः सुधिभ्यः। सुधियः सुधियः सुधिभिः सुधिभ्यः। सुधीभ्यः सुधियां सुधिषु हे सुधियः। सुधिभ्यः सुधियां सुधिषु हे सुधियः। सखी आ गया ना, दीर्घीकरण। सखायम इच्छति थी, सखी सखा को चाहने वाला, यह भी पुल्लिंग है। सखा सखायम सख्या सखे। सखा सखायं सख्या सखे। सख्युः सख्युः सखी सखिः। सख्यु सख्यु सखी हे सखी। सखायौ सखायौ सखीभ्यां सखीभ्यां। सखायौ सखायौ सखीभ्यां सखीभ्यां। सखीभ्यां सख्यो सख्यो हे सखायौ। सखीभ्यां सख्यो सख्यो हे सखायौ। सखायः सख्या सखिभिः सखीभ्यः। सखायः सख्यः सखिभिः सखीभ्यः। सखीभ्यः सख्यां सखिषु हे सखायः। सखीभ्यः सख्यां सखीषु हे सखायः। उकारांत, ह्रस्व उकारांत पुल्लिंग शब्द है भानु, मतलब सूर्य। भानुः भानुं भानुना भानवे। भानु भानुं भानुना भानवे। भानुः भानुः भानौ हे भानो। भानो भानो भानौ हे भानो। भानु भानु भानुभ्यां भानुभ्यां। भानु भानु भानुभ्यां भानुभ्यां। भानुवो भानुवो, नहीं नहीं भानु नहीं नहीं, फिर से आप द्विवचन का फिर से देखिए। भानु भानु भानुभ्यां भानुभ्यां। भानु भानु भानुभ्यां भानुभ्यां। भानुभ्यां भानुवो भानुवो हे भानु। भानुभ्यां भानुवो भानुवो हे भानु। भानवः भानून् भानुभिः भानुभ्यः। भानवा भानून् भानुभिः भानुभ्यः। भानुभ्यः भानूनां भानुषु हे भानवः। भानुभ्यः भानुनां भानुषु हे भानवः। दीर्घ उकारांत पुल्लिंग शब्द है स्वयंभू, मतलब ब्रह्मा। स्वयंभू स्वयंभुवं स्वयंभुवा स्वयंभुवे। स्वयंभुवः स्वयंभुवं स्वयंभुवा स्वयंभुवे। स्वयंभुवः स्वयंभुवा स्वयंभुवी हे स्वयंभू। स्वयंभुवः स्वयंभुवः स्वयंभुवी हे स्वयंभुवः। हे स्वयंभुवा नहीं है संबोधन के एक वचन में, हे स्वयंभू विसर्ग के साथ। स्वयंभुवौ स्वयंभुवौ स्वयंभुभ्यां स्वयंभुभ्यां। स्वयंभुवौ स्वयंभुवौ स्वयंभुभ्यां स्वयंभुभ्यां। स्वयंभुभ्यां स्वयंभुवो स्वयंभुवौ हे स्वयंभुवौ। स्वयंभुभ्यां स्वयंभुवो स्वयंभुवो हे स्वयंभुवौ। स्वयंभुवः स्वयंभुवा स्वयंभुभिः स्वयंभुभ्यः। स्वयंभुवः स्वयंभुवः स्वयंभुभिः स्वयंभुभ्यः। स्वयंभुभ्यः स्वयंभुवां स्वयंभुषु हे स्वयंभुवः। स्वयंभुभ्यः स्वयंभुवां स्वयंभुषु हे स्वयंभुवः। अरिकारांत पुल्लिंग शब्द है पितृ, मतलब पिता। खूब पूछता है परीक्षा में, हर परीक्षा में।
पिता पितरं पित्रा पित्रे पिता पितरं पित्रा पित्रे पितुः पितुः पितरिः पितः पितुः पितुः पितरिः पितः पितरि रम छोटी मात्रा सप्तमी एकवचन में पितरौ पितरौ पितृभ्यां पितृभ्यां पितरौ पितरौ पितृभ्यां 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 पितृ पितृः पितरौ पितृभ्यां पित्रोः पित्रोः हे पितरौ पितरः पितॄन् पितृभिः पितृभ्यः पितरः पितॄन् पितृभिः पितृभ्यः पितॄणां पितृभ्यः पितॄणां पितृषु हे पितरः पितृभ्यः पितॄणां पितृषु हे पितरः। इसका बहुवचन एक बार और देख लेते हैं। पितरः पितॄन् पितृभिः पितृभ्यः पितरः पितॄन् पितृभिः पितृभ्यः पितृभ्यः पितॄणां पितृषु हे पितरः पितृभ्यः पितॄणां पितृषु हे पितरः। नृ मतलब मनुष्य। ना नरं नृ नरं नृ नूः नूः नरिहे नः नू नरी हे नः नरौ नरौ नृभ्यां नृभ्यां नरौ नरौ नृभ्यां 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 नरो नरो हि नरौ नृभ्यां नरो हे नरौ नरः नृभिः नृभ्यः नरः नृभिः नृभ्यः नृभ्यः नृणां नृणां नृषु हे नरः नृभ्यः नृणां नृणां नृषु हे नरः। दात्री माने देने वाला। दाता दातारं दात्रा दात्रे दाता दातारं दात्रा दात्रे दातुः दातुः दातरिः दातः दातुः दातुः दातरी हे दातः रम छोटी मात्रा सप्तमी एकवचन में दातरी दातारौ दातारौ दातृभ्यां दातृभ्यां दातारौ दातारौ दातृभ्यां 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 दात्रोः दात्रो हे दातारो दातृभ्यां दात्रोः दात्रोः हे दातारौ दातारः दात्रीन् दातृभिः दातृभ्यः दातार दात्रीन् दातृभिः दातृभ्यः दातृभ्यः दातॄणां दातृषु हे दातारः दातृभ्यः दातॄणां दातृषु हे दातारः। आज यहीं तक पुल्लिंग हमने शब्द रूप जो है संपूर्ण किया। आज यहीं तक, फिर अगले वीडियो में हम नपुंसक लिंग को लेके आएंगे जितना भी होगा हमारे टीजीटी के सिलेबस में। तब तक के लिए नमः संस्कृताय। फिर अगले वीडियो में आपके साथ मिलेंगे। तब तक के लिए आपसे विदा लेते हैं।